परमजी शक्तितः 2023 अक्टूबर मासः सफलः अभवत्। अत एव मासिक परम निवेदनः। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। परम जी, अस्मिन् परम निवेदने स्वस्यं दिव्यं शक्तिं ददातु। अक्टूबर मासे मम कृते च पितृवाय कृते लाभप्रदं कृत्वा अस्मिन् मासे मम व्यवसाये, व्यापारे, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य सम्यक् उपयोगः करणीयः। पितृवाय प्रचारे अपि व्ययः भविष्यति। ऋणं मुक्तं कुरु। धनेन प्रगति कृत्वा अपि अहं परमजी सन्मुखे, सर्वेषां पितृवाय कार्यकर्तॄणां सन्मुखे च सर्वदा विनयशीलः भविष्यामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। अहम् आयवृद्धि पितृवाय कक्षायां भागं गृह्णामि। मम भौतिकविकासः शीघ्रं भवतु। मम लक्ष्याणि अतिक्रम्य मम स्थगितं कार्यं शीघ्रं सम्पादयतु। अक्टूबर मासे यत् करोमि तत् अन्येषां कृते प्रेरयामि। तानि सर्वाणि मनोरथानि साकारं कुर्वन्तु। यशः ददातु। अहम् अतीव उत्तम पितृवाय अभियानकः भवितुम् इच्छामि। मिशन पितृवाय कैलेंडर। प्रत्येक द्वारे मम क्षेत्रे सप्ताहे एकमतः 10 घण्टाः पितृवाय कैलेंडर तथा गुडलक पत्रकार्ड इति प्रस्तावः निरन्तरः भविष्यति। मम प्रचारकार्यस्य प्रतिवेदनं बुधवासरे मासस्य अन्तिमदिने च डॉक्टर अजितस्य समक्षं प्रतिवेदनं करिष्यामि। कृषकान् वक्ष्यति। पितृवाय शक्तिः अधिकानि सस्यानि भविष्यति। पशूनां दुग्धस्य वर्धते, गुणवत्ता वर्धते, बहुलाभः भविष्यति। शौर्य ददातु। अपरिचितेभ्यः पितृवाय इत्यस्य प्रचारार्थ साहसं वर्धयतु। पितृवाय इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवायकर्ता अस्मि। अन्येषाम् अपि करिष्यामि। अक्टूबर मासे अस्मिन् शरदृतौ शरीरं मनः च अधिकं स्वस्थं तिष्ठति। रोगप्रतिरोधकशक्तिः वर्धते। शीत, मलेरिया, डेंगू इत्यादयः रोगाः न भवेयुः। यदि आहतः भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। अहं मासस्य अन्तिमे रविवासरे रोगनिवारण पितृवाय ऑनलाइन क्लास प्रदास्यामि। मनः च मम कृते पितृवाय कृते सुखी कुरु। अहं नित्यपरमयोगं करिष्यामि। प्रतिदिनं 3 वारं नित्यपरमयोगं च 3 वारं विशेषपरमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। शीघ्रं निर्णयं कुर्वन्तु। अग्रे गच्छन्तु। मनसि दोषान् अपसारयतु। परम ध्याने अद्भुतः अनुभवः भवतु। ऊर्जा, आत्म उत्साह तिष्ठतु। न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पितृवाय सार्वजनिककार्यमपि करिष्यामि। शुक्रवासरे परमजी ध्यान कक्षा प्रदास्यामि। अक्टूबर मासे पितृवाय इत्यस्य तार्किकप्रचाराय विशेषबुद्धिः ददातु। अहं जनान् अपि एतत् वक्ष्यामि। भवतः ईश्वरः धर्मस्य अनुसरणं कुर्वन्तु, परन्तु पितृवाय इत्यस्य शक्तीनां यत्किमपि स्थगितं कार्यं भविष्यति। रोगे राहतं भविष्यति। आयः वर्धते।
प्रतिदिन ऑनलाइन P3Y कक्षाः किराये निरन्तरं दास्यति। देशव्यापी सम्पूर्णविश्वे विपदि स्थितानां जनानां गुड्लक् पप्रकार्ड् अर्पयामि। पप्र परं योगं पाठयिष्यामि। अहं जनान् P3Y इत्यस्य 3 महान् सूत्राणि वदन् एव भविष्यामि। सत्यं P3Y कार्य करिष्यति। लोके तादृशी विधिः नास्ति यत्र P3Y शक्तिः न गता। पात्रता, प्रामाणिकता, आज्ञापालन, शौर्यं। हसन्तः भवतु, हसन्तः भवतु। P3Y वर्ग पूरयतु। उमरगामं भ्रमणं कुर्वन् एव तिष्ठतु। जयघोष। प्रचारं विना मोक्षः नास्ति। मम कुले शान्तिः सुखं च भवतु। मया अनावश्यक क्रुद्धं न कर्तव्यं। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति, ते सम्यक् मार्गदर्शनं प्राप्नुवन्ति। उत्तमं सङ्गति ददातु। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। परीक्षायाम् उत्तमाः अङ्काः प्राप्ताः। मम बुद्धिं ददातु। बालकान् सम्यक् मूल्यानि ददातु। सत्यं शिक्षयतु। P3Y शिक्षयतु। कुशलछात्रः परं निवेदनं पाठयिष्यति। परं विद्यामन्त्रदीक्षा च ते दास्यामि। गृहे धनं वर्धयेतु। परं लक्ष्मीमन्त्रदीक्षा अपि गृह्णामि। P3Y गर्भगीता पठिष्यति। पितृभ्यः शान्तिं ददातु। पितृदोष वास्तुदोष सर्वदोष हरे। पनोति ग्रहाणां दुष्प्रभावः। शत्रुस्य दुष्टदृष्टि, हानिकारक संगति, ऊर्ध्ववायु, दुष्टात्मा, आर्थिक समस्या, दुर्घटना, अग्नि, भूकंप, तूफान, जल प्रलय, प्राकृतिक आपदा, नकारात्मक विचार इत्यादिभ्यः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। यः उमरगाम गच्छति तस्य पूर्वजाः मुक्ताः भवन्ति। गम्भीरस्थितिः न आगन्तु। अहर्ति यदि आगच्छति तर्हि अहं P3Y शक्तिना सह पारं करोमि। उमरगामे परमजीनां PDME शक्तिः कुम्भशक्तिः स्थापितः अस्ति। उमरगाम P3Y केन्द्रस्य यात्रां शुभकामना शीघ्रं साकाराः भवन्ति। परमजी आदेशानुसार अधिक P3Y शक्ति साधक कट्टर P3Y कर्ता उमरगाम PDME यात्रां निरन्तरं करिष्यति। श्राद्ध पक्ष पितृशान्ति उमरगाम PDME यात्रा P3Y यज्ञ क्लास अक्टूबर 8 रविवासरः प्रातः 9 समुद्रतट पितृशान्ति परमयोग प्रातः 10 PDME केन्द्र कक्षा उमरगाम P3Y केन्द्र आगन्तु। मोबाइल +918849969887 सूचयिष्यति। P3Y पञ्चाङ्गे उल्लिखितान् सर्वाणि उत्सवान् वर्ग प्रेमेण आचरति। P3Y विद्यार्थी कक्षा अक्टूबर 1, मासिक शिवरात्रि अक्टूबर 12, अमावस अवरोध निवारण P3Y कक्षा अक्टूबर 14, अश्विन नवरात्रि विशेष शक्ति पर्व कक्षा अक्टूबर 15 दिनात् आरंभ। परमजी कृपा अवतरण दिन अक्टूबर 21। परमजी जुलूस अक्टूबर 22। शरद पूर्णिमा डॉक्टर अजित जन्मदिवस P3Y उत्सव कक्षा अक्टूबर 28। दशहरा P3Y महोत्सव कक्षा अक्टूबर 24। अपराह्ये 1:30 दिवालीबाग SMC कम्युनिटी हॉल सूरत। दशहरा सफलतां प्राप्तु अहं यथाशक्ति एतस्य महोत्सववर्गस्य आतिथ्यं करिष्यामि। डॉक्टर अजितः यूट्यूब
2-3 मिनिट् यावत् वीडियोषु जनानां प्रश्नानाम् उत्तरं दत्तवान् इति सः अहं पश्यामि। डॉक्टर अजितस्य पृथ्वीवाय् उपलब्धिदिवसः सितम्बर् 17 दिनाङ्के आन्तर्राष्ट्रीयपृथ्वीवायुप्रचारदिवसः घोषितः। अहं स्वक्षेत्रे 2-5 दिवसपर्यन्तं पृथ्वीवायुप्रचारयात्रायाः अपि आयोजनं करिष्यामि। अम्बालाल भाई तथा डॉक्टर हसमुख उमरगामे पुनः पुनः निवसते। अहमपि मम सुविधानुसारं कार्याणि करिष्यामि। उमरगामं निवसतु। अक्टोबर् मासस्य प्रारब्धः परमजी भवतः समर्पितः। मम भद्रं कुरु। अत एव अहम् अस्य मासिकं परमनिवेदनस्य बहुप्रचारं करिष्यामि। अस्मिन् मासे सत्कर्म करिष्यामि। पृथ्वीवायुकर्मचारिणां सेवां करिष्यामि। तेषां प्रति च सद्व्यवहारं करिष्यामि। पृथ्वीवायुकेन्द्रं स्वच्छं स्थापयिष्यामि। वर्तमानसमये अपेक्षया अधिकं सुखी, समृद्धं, शान्तं, स्वस्थं, रोगमुक्तं, आनन्दितं, पराक्रमी, वीरं, विनयशीलं च मा कुरु। मम अक्टोबर् मासः पृथ्वीवायुशक्तिसह श्रेष्ठं भवतु। आवश्यकतानुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल +91 81 60 71 1859 संपर्कं करिष्यति। पप्रवादसम् इच्छाः साकाराः भवन्ति। पकर्धनं मुद्रासु यस्मिन् भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्ति दास्यति। परमजी 1 लीटरो जलं वा 1 पुष्पं वा अर्पयिष्यति। पप्रवा 11 इच्छाः साकाराः भवन्ति एव अहं पकर् मध्ये एकं नूतन व्यक्ति गुड्लक् पप्रकार्ड् प्रदास्यामि। पृथ्वीवायुपुस्तकेभ्यः लाभस्य सूचनां दास्यामि। एकम् ऑनलाइन पृथ्वीवायुकक्षायां भागं गृह्यात्। पृथ्वीवायु वेबसाइट p3ythf.com भ्रमणं करिष्यति। मम अद्भुत पृथ्वीवायु अनुभवं व्हाट्सएप द्वारा 1-2 मिनिट् यावत् मध्ये लिखति। मम गृहे पृथ्वीवायु परम ज्ञान मैगजीन् आदेशिष्यामि। इति मासिक परम निवेदनं तस्य फलं च परमजी भवतः समर्पितः।